स्तोत्रम्। जय कामेशी चामुण्डे जय भूतापहारिणी, जय सर्वगते देवी कामेश्वरि नमोस्तुते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षि त्रिलोचने, भीमरूपे शिवे विद्ये कामेश्वरि नमोस्तुते। माला जये जये जम्बे भूताक्षी क्षुभिते क्षये, महामाये महेशानि कामेश्वरि नमोस्तुते। कराळी विकराळी च कामेश्वरि प्रिये, कामेश्वरि प्रिये। काली कराळ विक्रान्ते कामेश्वरि नमोस्तुते। सर्वशास्त्रसारभूते कामेश्वरि नमोस्तुते। कामरूपप्रदीपे च नीलकूटनिवासिनी, निशुम्भशुम्भमतनी कामेश्वरि नमोस्तुते। कामानां देहि मे नित्यं कामेश्वरि नमोस्तुते। कामाख्ये कामरूपस्ते कामेश्वरि हरिप्रिये, वपानाढ्यमहावक्त्रे तथा त्रिभुवनेश्वरी, महिषासुरवदे देवी कामेश्वरि नमोस्तुते। चाकदुष्टे महाभीमे कामाख्ये सुरवन्दिते, जय कामप्रदे तुष्टे कामेश्वरि नमोस्तुते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः, अष्टम्यां च तत्चतुर्दश्याम् उपवासी नरोत्तमः, संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृणुयात् भक्त्या तव देवी समुद्भवं, सर्वपापविनिर्मुक्तः परं निर्वाणमृच्छति। श्रीकामरूपेश्वरि भास्करप्रभे प्रकाशिताम्भोजनिभायतानने, सुरारिरक्षस्तुतिपातलोत्सुके त्रयीमये देवनुते नमामि। सितासिते रक्तपिशाङ्कविग्रहे स्वरूपाणि यस्याः प्रतिभान्ति तानि, विकाररूपा च विकल्पितानि शुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके, विश्वाधारे महामाये कामेश्वरि नमोस्तुते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणि, या कालगम्ये परे शान्ते कामेश्वरि नमोस्तुते। या सुषुम्नान्तराळस्था चिन्त्यते ज्योतिरूपिणी,